श्री शनि वज्र पंजर कवचम। ओम श्री गणेशाय नमः। विनियोगः। ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य तस्य पृषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। शृणुध्वमृषः सर्वे शनि पीडाहरं महत् कवचम शनि राजस्य सौरेरिदमनुत्तमं कवचम देवतावासं वज्र पंजर संज्ञकं शनैश्चर कीर्तिकरं सर्व सौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनंदनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्त्रीकण्ठस्य मे कंठं भुजो पातु महाभुजः स्कंदो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यं भ्राता कुक्षिं पावस्थिस्तथा नाभिं ग्रहपति पातु मंदः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादो मंदगतिः पातु सर्वांगं पातु पिप्पलः अंगोपांगानि सर्वाणि रक्षेण मे सूर्यनंदनः इत्येतकवचं दिव्यं पठे सूर्यसुतश्च यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः वयै जन्मद्वितीयस्तो मृत्यु स्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठति नित्यं न पीडा जायते क्वचित् इत्येतकवचं दिव्यं सौर्यनिर्मितं पुरा द्वादशाष्टं जन्मस्त दोषा नाश्यते सदा जन्म लग्ने स्थितान् दोषान् सर्वान् नाश्यते प्रभु। शृणुध्वमृषः सर्वे शनि पीडाहरं महत् कवचं शनि राजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्र पंजर संज्ञकं शनैश्चर कीर्तिकरं सर्व सौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनंदनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्त्रीकण्ठस्य मे कंठं भुजो पातु महाभुजः स्कंदो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यं भ्राता कुक्षिं पावस्थिस्तथा नाभिं ग्रहपति पातु मंदः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादो मंदगतिः पातु सर्वांगं पातु पिप्पलः अंगोपांगानि सर्वाणि रक्षेण मे सूर्यनंदनः इत्येतकवचं दिव्यं पठे सूर्यसुतश्च यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः वयै जन्मद्वितीयस्तो मृत्यु स्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठति नित्यं न पीडा जायते क्वचित् इत्येतकवचं दिव्यं सौर्यनिर्मितं पुरा द्वादशाष्टं जन्मस्त दोषा नाश्यते सदा जन्म लग्ने स्थितान् दोषान् सर्वान् नाश्यते प्रभु। शृणुध्वमृषः सर्वे शनि पीडाहरं महत् कवचं शनि राजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्र पंजर संज्ञकं शनैश्चर कीर्तिकरं सर्व सौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनंदनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्त्रीकण्ठस्य मे कंठं भुजो पातु महाभुजः स्कंदो पातु शनिश्चैव
करो पातु शुभप्रदः, वक्षः पातु यं भ्राता, कुक्षिं पावस्थिस्तथा, नाभिं ग्रहपति पातु, मन्दः पातु कटिं तथा, उरु ममान्तकः पातु, यमो जानुयुगं तथा, पादो मन्दगतिः पातु, सर्वाङ्गं पातु पिप्पलः, अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतकवचं दिव्यं पठे सूर्यसुतश्च यः, न तस्य जायते पीडा, प्रीतो भवति सूर्यजः। वयै जन्मद्वितीयस्तो मृत्यु स्थानगतोऽपि वा, कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे, कवचं पठत नित्यं न पीडा जायते क्वचित्। इत्येतकवचं दिव्यं सौरिर्निर्मितं पुरा, द्वादशाष्टं जन्मस्त दोषा नाश्यते सदा, जन्मलग्ने स्थितान् दोषान् सर्वान् नाश्यते प्रभु। क्षणुध्वमृषः सर्वे शनि पीडाहरं महत्, कवचं शनिराजस्य सौरेरिदमनुत्तमं, कवचं देवतावासं वज्रपञ्जरसंज्ञकं, शनैश्चरकीर्तिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः, नेत्रे छायात्मजः पातु, पातु कर्णो यमानुजः, नासां वैवस्वतः पातु, मुखं मे भास्करः सदा, स्त्रीकण्ठस्य मे कण्ठं, भुजो पातु महाभुजः, स्कन्दो पातु शनिश्चैव, करो पातु शुभप्रदः, वक्षः पातु यं भ्राता, कुक्षिं पावस्थिस्तथा, नाभिं ग्रहपति पातु, मन्दः पातु कटिं तथा, उरु ममान्तकः पातु, यमो जानुयुगं तथा, पादो मन्दगतिः पातु, सर्वाङ्गं पातु पिप्पलः, अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतकवचं दिव्यं पठे सूर्यसुतश्च यः, न तस्य जायते पीडा, प्रीतो भवति सूर्यजः। वयै जन्मद्वितीयस्तो मृत्यु स्थानगतोऽपि वा, कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे, कवचं पठत नित्यं न पीडा जायते क्वचित्। इत्येतकवचं दिव्यं सौरिर्निर्मितं पुरा, द्वादशाष्टं जन्मस्त दोषा नाश्यते सदा, जन्मलग्ने स्थितान् दोषान् सर्वान् नाश्यते प्रभु। क्षणुध्वमृषः सर्वे शनि पीडाहरं महत्, कवचं शनिराजस्य सौरेरिदमनुत्तमं, कवचं देवतावासं वज्रपञ्जरसंज्ञकं, शनैश्चरकीर्तिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः, नेत्रे छायात्मजः पातु, पातु कर्णो यमानुजः, नासां वैवस्वतः पातु, मुखं मे भास्करः सदा, स्त्रीकण्ठस्य मे कण्ठं, भुजो पातु महाभुजः, स्कन्दो पातु शनिश्चैव, करो पातु शुभप्रदः, वक्षः पातु यं भ्राता, कुक्षिं पावस्थिस्तथा, नाभिं ग्रहपति पातु, मन्दः पातु कटिं तथा, उरु ममान्तकः पातु, यमो जानुयुगं तथा, पादो मन्दगतिः पातु, सर्वाङ्गं पातु पिप्पलः, अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतकवचं दिव्यं पठे सूर्यसुतश्च यः, न तस्य जायते पीडा, प्रीतो भवति सूर्यजः। वयै जन्मद्वितीयस्तो मृत्यु स्थानगतोऽपि वा, कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे, कवचं पठत नित्यं न पीडा जायते क्वचित्। इत्येतकवचं दिव्यं सौरिर्निर्मितं पुरा, द्वादशाष्टं जन्मस्त
दोषा नाश्यते सदा। जन्मलग्ने स्थितान् दोषान् सर्वान् नाश्यते प्रभु। शृणुध्वमृषः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरकीर्तिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्त्रीकण्ठस्य मे कण्ठं भुजो पातु महाभुजः। स्कन्दो पातु शनिश्चैव करो पातु शुभप्रदः। वक्षः पातु यं भ्राता कुक्षिं पावस्थिस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतकवचं दिव्यं पठे सूर्यसुतश्च यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। वयैर्जन्मद्वितीयस्तो मृत्युस्थानगतोऽपि वा। कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठति नित्यं न पीडा जायते क्वचित्। इत्येतकवचं दिव्यं सौरिर्निर्मितं पुरा। द्वादशाष्टं जन्मस्त दोषा नाश्यते सदा। जन्मलग्ने स्थितान् दोषान् सर्वान् नाश्यते प्रभु। शृणुध्वमृषः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरकीर्तिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्त्रीकण्ठस्य मे कण्ठं भुजो पातु महाभुजः। स्कन्दो पातु शनिश्चैव करो पातु शुभप्रदः। वक्षः पातु यं भ्राता कुक्षिं पावस्थिस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतकवचं दिव्यं पठे सूर्यसुतश्च यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। वयैर्जन्मद्वितीयस्तो मृत्युस्थानगतोऽपि वा। कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठति नित्यं न पीडा जायते क्वचित्। इत्येतकवचं दिव्यं सौरिर्निर्मितं पुरा। द्वादशाष्टं जन्मस्त दोषा नाश्यते सदा। जन्मलग्ने स्थितान् दोषान् सर्वान् नाश्यते प्रभु। शृणुध्वमृषः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरकीर्तिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्त्रीकण्ठस्य मे कण्ठं भुजो पातु महाभुजः। स्कन्दो पातु शनिश्चैव करो पातु शुभप्रदः। वक्षः पातु यं भ्राता कुक्षिं पावस्थिस्तथा। नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु
यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतकवचं दिव्यं पठे सूर्यसुतश्च यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः वयै जन्मद्वितीयस्तो मृत्युस्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठति नित्यं न पीडा जायते क्वचित् इत्येतकवचं दिव्यं सौर्यनिर्मितं पुरा द्वादशाष्टं जन्मस्त दोषा नाश्यते सदा जन्मलग्ने स्थितान् दोषान् सर्वान् नाश्यते प्रभु शृणुध्वमृषयः सर्वे शनि पीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरकीर्तिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्त्रीकण्ठस्य मे कण्ठं भुजो पातु महाभुजः स्कन्दो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यं भ्राता कुक्षिं पावस्थिस्तथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतकवचं दिव्यं पठे सूर्यसुतश्च यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः वयै जन्मद्वितीयस्तो मृत्युस्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठति नित्यं न पीडा जायते क्वचित् इत्येतकवचं दिव्यं सौर्यनिर्मितं पुरा द्वादशाष्टं जन्मस्त दोषा नाश्यते सदा जन्मलग्ने स्थितान् दोषान् सर्वान् नाश्यते प्रभु शृणुध्वमृषयः सर्वे शनि पीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरकीर्तिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्त्रीकण्ठस्य मे कण्ठं भुजो पातु महाभुजः स्कन्दो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यं भ्राता कुक्षिं पावस्थिस्तथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतकवचं दिव्यं पठे सूर्यसुतश्च यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः वयै जन्मद्वितीयस्तो मृत्युस्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठति नित्यं न पीडा जायते क्वचित् इत्येतकवचं दिव्यं सौर्यनिर्मितं पुरा द्वादशाष्टं जन्मस्त दोषा नाश्यते सदा जन्मलग्ने स्थितान् दोषान् सर्वान् नाश्यते प्रभु शृणुध्वमृषयः सर्वे शनि पीडाहरं महत्
कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरकीर्तिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्त्रीकण्ठस्य मे कण्ठं भुजो पातु महाभुजः स्कन्दो पातु शनिश्चैव करो पातु शुभप्रदः वक्षः पातु यं भ्राता कुक्षिं पावस्थिस्तथा नाभिं ग्रहपति पातु मन्दः पातु कटिं तथा उरो ममान्तकः पातु यमो जानुयुगं तथा पादो मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतकवचं दिव्यं पठे सूर्यसुतश्च यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः वयै जन्म द्वितीयस्तो मृत्यु स्थानगतोऽपि वा कलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठत नित्यं न पीडा जायते क्वचित् इत्येतकवचं दिव्यं सौरिर्निर्मितं पुरा द्वादशाष्टं जन्मस्त दोषा नाश्यते सदा जन्मलग्ने स्थितान् दोषान् सर्वान् नाश्यते प्रभु इति श्री ब्रह्मांड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचं संपूर्णम्।